व्याख्या मुद्रां करसरसिजै पुस्तकं शङ्खचक्रे बिभ्रद्भिन्नस्फटिकरुचिरे पुण्डरीके निषण्णः अम्लानश्रीरमृतविशदैरंशभिः प्लावयन्माम् आविर्भूयादनघमहिमा मानसे वागधीशः। कृष्णाय वासुदेवाय हरये परमात्मने प्रणतक्लेशनाशाय गोविन्दाय नमो नमः। संस्कृतशौर्यम् इति आमुखपटले सम्बद्धाः समेऽपि विद्वांसः समेऽपि जिज्ञासवः छात्राः सहृदयाः सज्जनाः एतस्य संस्कृतशौर्यम् इति आमुखपटलस्य संस्थापकः प्रबन्धकश्च डॉक्टर राजकुमारः समेषां स्वागतं वर्तते तस्मिन् महाभाष्यव्याख्याने। मान्याः, साम्प्रतं महाभाष्यस्य षष्ठाध्यायस्य प्रथमपादस्य व्याख्यानं चलति। अद्य मीनाति मीनोति नीगां ल्यपि च विभाषा लीयतेः एवं विभेतेर्हेतुभये सृजदिशोर्झल्यमकिति एतेषां सूत्राणां व्याख्यानम् अद्य भवितुमर्हति। पूर्वं मीनाति मिनोति नीगां ल्यपि च इति सूत्रं वर्तते। पूर्वं काशिकादृष्ट्या एतस्य विचारः भवति, अनन्तरं भाष्यदृष्ट्या। काशिकाकारः कथयति मीनाति मिनोति दीगां ल्यपि च इति सूत्रे आदे च उपदेशे शिति इत्यस्मात् सूत्रात् आदे च उपदेशे इति पदद्वयस्य अत्र अनुवृत्तिर्भवति। मीनात्यत्र मीय हिंसायाम् इति धातुः वर्तते, मिनोत्यत्र डूमीय प्रक्षेपणे इति धातुः, दिङ्क्षय इति धातुः। एवं भूताः त्रयः धातवः वर्तन्ते। एतेषां धातूनां ल्यपि विषये चकारात् एचश्च विषये उपदेशे एव प्राक् प्रत्ययोत्पत्तेः अलुन्त्यस्य स्थाने आकारादेशः भवति, अर्थात् आकारान्तादेशः भवति इत्यर्थः। प्रयोगः यथा भवति प्रमाता प्रमातव्यं प्रमातुं प्रमाय, निमाता निमातुं निमातव्यं निमाय, उपदाता उपदातव्यं उपदातुं उपदाय। अर्थात् अत्र प्रपूर्वक मींग धातुः अत्र त्रिच प्रत्ययः, तब्यत् प्रत्ययः, तुमुन् प्रत्ययः, ल्यप प्रत्ययः। एवं चत्वारः प्रत्ययाः अत्र उदाहरणाय दत्ताः सन्ति। तत्र त्रिचि परे, तब्यत् प्रत्यये परे, तुमुन् प्रत्यये परे, ल्यप परे। जय श्री राम। अत्र मीनाति मीनोति दीगां ल्यपि च इति सूत्रेण ईकारस्य आत्विक कृते अत्र स्वादिकार्ये च कृते सति प्रमाता प्रमातव्यं प्रमातुं प्रमाय इति भवति। एवमेव निपूर्वक मीय धातुः यः भवति तत्रापि ल्यपि प्राक् अत्र ल्यपि विषये अत्र उपदेशे प्रत्योत्पत्तेः प्रागेव अत्र अन्त्यस्य वर्णस्य स्थाने आत्तुं भवति। तेन नीमा त्रि नीमातव्य नीमा तवा ल्यप। एवं सति निमाता निमातुं निमातव्यं निमाय इत्येवं रूपाः भवन्ति, रूपाणि भवन्ति। एवं उपपूर्वक दीङ् धातु वर्तते। अत्रापि
यदा आत्वम अनेन सूत्रेण क्रियते तदा त्रिचि उपदाता तब्यत् प्रत्यय उपदातव्यम तून प्रत्यय उपदातुम त्वल कृते अनंतरम लेपि च जाते उपदाय एवं भूतानि एतानि उदाहरणानि एतस्य सन्ति। उपदेशेव आत्मविधानात् वर्णान्तलक्षणः प्रत्ययः अत्र न भवति। अत्र वर्णान्तलक्षणस्य इत्यस्य यथा इवर्णान्तात् धातोः आवर्णान्तधातोः एवं भूतः यः प्रत्ययः सः अवर्णान्तलक्षणः प्रत्ययः स न भवति। तेन अत्र किं जायते आकारान्तलक्षणश्च भवति। आकारान्तलक्षणः इत्युक्ते यथा अत्र औपस्योपसर्गसूत्रेण विहितः यः प्रत्ययः सः भवति इत्यर्थः। ईषत् उपादानम् इति घञ् ऋचौ भवतः ईषत् उपादानम् अत्र युच् प्रत्ययः वर्तते। अत्र घञ् प्रत्ययः अथ च युच् प्रत्ययः एतौ द्वौ प्रत्ययोपि अत्र भवतः इति कथनं वर्तते काशिकाकारस्य। तो इत्थम् एतत् सूत्रम् अत्र व्याख्यातं भवति। भाष्ये तावत् विचारः क्रियते। भाष्यकारः अत्र किं कथयति? भाष्यकारः अत्र वदति यत् मीनात्यादीनाम् आत्वे उपदेशवचनं प्रत्ययविध्यर्थम्। यथा पूर्वम् उक्तम् आसीत् काशिकायां मीनाति मिनोति दीगां ल्यपि च इति सूत्रे आदेच उपदेशे आदेच इति पदस्य उपदेशे इति पदस्य अत्र अनुवृत्तिर् जायते। तद्विषये अयं प्रश्नः वार्तिककारस्य वर्तते। मीनात्यादीनाम् आत्वे उपदेशवचनं प्रत्ययविध्यर्थम्। प्रत्ययविधानार्थम् उपदेशे प्रत्ययविधानं भवति इत्यर्थः। अर्थात् प्रत्योत्पत्तेः प्रागेव तद्विषये इत्युक्तं वर्तते। अतएव मीनात्यादीनाम् आत्वे उपदेशिवद् भावः वक्तव्यः। कथम् उपदेशिवद् भावः वक्तव्यः? यतोहि यदा धातुपाठे धातोः पाठः वर्तते सः पाठः एव उपदेशः तत्र भवति। अतएव तत्र उक्तं धातुसूत्रगणोणादि वाक्यलिङ्गानुशासनमागम प्रत्यादेशाः उपदेशाः प्रकीर्तिताः इत्युक्तं वर्तते। तो अत्र मीनातीनाम् इत्यत्र आत्वे उपदेशोद्भावः वक्तव्यः। किमर्थं वक्तव्यः इत्युक्ते उच्यते उपदेशावस्थायाम् आत्मं भवति इति वक्तव्यम्। उपदेशावस्थायाम् इत्युक्ते यत् स्वरूपं धातु उपदेशे विद्यते तस्मिन्नेव समये तत्र आत्मं भवति इत्यर्थः। किं प्रयोजनं वर्तते तस्मिन् समये आत्मविधानस्य? उच्यते प्रत्ययविध्यर्थम्। येन प्रत्ययः स्यात्। यतोहि उपदेशावस्थायाम् आत्मीकृते इष्टः प्रत्ययविधिर् यथा स्यात्। अर्थात् आकारान्तलक्षणः यः प्रत्ययः सः भवति इत्यर्थः। तेन यथा पूर्वम् उक्तम् आसीत् उपदेशावस्थायाम् आत्मं भवति अर्थात् प्रत्योत्पत्तेः प्राक् आत्मं भवति इत्यर्थः। काशिकाकारेण तथा स्पष्टीकृतम् आसीत्। अतएव भाष्यकारः कथयति उपदेशावस्थायाम् आत्मे कृते इष्टः प्रत्ययविधिर् यथा स्यात्। उपदेशिवद् भावः वक्तव्यः इत्यस्य तात्पर्यं कैयटः कथयति। उपदेशिनः आकारान्ताः या वा प्रहृतयः ये धातवः सन्ति आकारान्तनिमित्तप्रत्ययः प्रकृतित्वं यथा प्रतिपद्यन्ते
तथा मीनात्यदयोपित्यर्थः इति तात्पर्यं वर्तते। प्रत्ययः तत्र प्रश्नः भवति, के पुनः एवं भूताः प्रत्ययाः ये उपदेशिवत् भावं प्रयोजयन्ति। उच्यते काः कास्तावन् न प्रयोजयन्ति। प्रश्नः भवति काः एवं भूताः प्रत्ययाः ये उपदेशिवत् भावं न प्रयोजयन्ति। तत्र काः इत्यस्य किं तात्पर्यं वर्तते? उच्यते काः इत्युक्ते क प्रत्ययः अथ च अङ् प्रत्ययः। तो अत्र क अङ् इति काः, अर्थात क प्रत्ययः भवति यथा आतोनुपसर्गे काः इति सूत्रेण क प्रत्ययः। एवमेव तत्र अपरः क प्रत्ययः भवति। एवं अंग प्रत्यय अपि आकारान् भवति। तो एवं काः इत्युक्ते क आ इति काः प्रत्यत्रयम् इत्यर्थः। अतएव अत्र काः इति बहुवचनम् अत्र वर्तते, केवलम् एकः एव प्रत्ययः नास्ति किल। अत्र प्रत्यत्रयम्, क प्रत्ययः पुनः क प्रत्ययः अङ् प्रत्ययः। यथा पूर्वम् अस्माभिः उक्तम् आसीत्, तत्र एकं सूत्रं वर्तते, क प्रत्यय विधायकम् अनुसर्गात् आकारान्तात् धातोः यः विहितो भवति सः प्रत्ययः आतोनुपसर्गे कः इत्येवं रूपः वर्तते। एवमेव द्वितीयः क प्रत्ययः यस्य विधायकं सूत्रम् अत्र वर्तते, अत्र आतश्चोपसर्गे इति। तो आतश्चोपसर्गे इत्यपि सूत्रम्, तत्र क प्रत्ययं विदधाति, यथा सुग्लः प्रज्ञः इति तस्य उदाहरणं सिद्धान्तकौमुद्याम् आयातम्। एवं तृतीयः अङ् प्रत्ययः स्त्रियाम् इक्तिरित्यधिकारे कथितः वर्तते, स्वः अङ् प्रत्ययं तत्सूत्रम् अङ् प्रत्ययं विदधाति। तादृशं स्वरूपम् आदाय एव अत्र काः इति बहुवचनं वर्तते। तत् अतएव अत्र काः इत्युक्तं प्रयोजन्ति काः, कास्तावन्न प्रयोजयन्ति। प्रश्नः पूर्वं कथयति काः इति, अर्थात् एते त्रयः प्रत्ययाः ये सन्ति ते उपदेशोद्भावं प्रयोजयन्ति। प्रश्नः भवति काः एवं भूताः प्रत्ययाः न प्रयोजयन्ति, नहीं, तत्र कथयति कास्तावन्न प्रयोजयन्ति, अर्थात् क अ इत्येते प्रत्ययाः उपदेशोद्भावं न प्रयोजयन्ति। प्रश्नः भवति कथं न प्रयोजयन्ति, किं कारणम्? उच्यते एचः इत्युच्यमाने न च केषु एच अस्ति, अत्र एच अस्त्येव नहीं, तर्हि कथं तत्र एते प्रत्ययाः न प्रयोजयन्ति भवान् वदति। उच्यते ण प्रत्ययः, घञ् प्रत्ययः, युज् प्रत्ययः। तो घ ण घञ युज् विधयः ये सन्ति ते तर्हि प्रयोजयन्ति। तात्पर्यं किमस्ति?
अत्र एते प्रत्ययाः उपदेशभावः अतएव न प्रयोजयन्ति यतो हि तत्र एच् इत्युच्यते न च केषु एच् अस्ति इति कृत्वा न प्रयोजयन्ति। ण प्रत्ययः घञ प्रत्ययः युज् प्रत्ययः एते प्रयोजयन्ति। यथा ण इत्यस्य उदाहरणम् अवदायः औपूर्वकदा धातुः अत्र ण प्रत्यय कृते सति अत्र उपदायः इति रूपं भवति। आतु चुण्पति नेते युगागमः जायते। एवं तत्र घञ प्रत्ययः अवदायः अत्रापि घञ प्रत्ययः भवति। अवदाय इत्यत्र अपूर्वक धिङ् धातोः आत्वे कृते सति अत्र ता अ इति भवति। युगागमे कृते सति अवदायः वर्तते। जय श्री राम। आत् इति घञः सिद्धः भवति। आकारान्तात् घञः सिद्धः भवति। प्रश्नः भवति किञ्च भोः आत् इति घञ उच्यते। भवान् आकारान्तात् घञ कथयति। उच्यते न खल्वपि आत् इत्युच्यते। आतस्तु विज्ञाते। अत्र आत् न कथ्यते अपितु आतस्तु विज्ञाते। आकारान्तात् प्रत्ययः विज्ञाते इत्यर्थः। कथम्? अविशेषेण घञ उत्सर्गः। अविशेषेण घञ प्रत्ययः सामान्य रूपेण प्रवर्तते। सः उत्सर्गः तस्य इवर्णान्तात् उवर्णान्तात् तत्र अचौ अपवादः। उवर्णान्तात् अच् प्रत्ययः इवर्णान्तात् उच् प्रत्ययः अच् प्रत्ययः जय श्री एवं राम। अचौ अपवादौ एतौ अच् प्रत्ययौ अपवादौ भवतः। तयोः उपदेशावस्थायाम् आत्वे कृते अपवादस्य निमित्तं नास्ति इति कृत्वा उत्सर्गेण अत्र घञ प्रत्ययः सिद्धः भवति। एवं च कृत्वा न च आतः इत्युच्यते आतस्तु विज्ञायते। अर्थात् आतः इति न उच्यते अपितु आतस्तु विज्ञायते। तेन युच् प्रत्यये ईषदवदानम् इति भवति। एवं स्ववदानम् इत्यपि भवति। आतः इति युच् अत्र सिद्ध्यति। युच् प्रत्ययः अत्र सिद्ध्यति। एवं एतस्य तात्पर्यं वर्तते। अग्रे तावत् भाष्यकारः कथयति इदं विप्रतिषिद्धम् एच् उपदेशे इति। उपदेशावस्थायां यः एच् तस्य आत्मं भवति इति कथनं यत् वर्तते तद् विपरीत कथनं वर्तते। विप्रसिद्ध न विपरीत कथनं। कथं विपरीत कथनं भवति? यदि एचः नोपदेशे यदि अत्र एचः क्रियते तर्हि उपदेशे एचः न भवति। अतोपदेशे तर्हि न एचः न स्यात्। एचश्च उपदेशश्च इति विप्रसिद्धम्। एच् स्यात् सोऽपि औपदेशिकः स्यात् इति विप्रसिद्धम्। कश्चन सामान्याधेता अत्र कथयति। तस्य समाधानं भवति एचश्च उपदेशे च इति सिद्धम्। एचः उपदेशे भवति यदा तदा सिद्धं भवति। उपदेशे नैतद् विप्रसिद्धम्। एतद् विप्रसिद्धम् अर्थात् विपरीत कथनमपि नास्ति। कथम्? आह अयम् एच उपदेशे इति। उपदेशे यः एच् तस्य आत्मं भवति। यदि एचः नोपदेशे अथ उपदेशे न एचः। यदा उपदेशे भवति अथ उपदेशे न भवति तदा एचः अपि आत्मं भवति। ते वयं विषयं विज्ञास्यामः। वयं विषयं विज्ञास्यामः। कश्च विषयः? एज् विषयः एव भवति। सः विषयः तत्र उच्यते यदा इत्थं जातं
यदि नैतद् विपरीतसिद्धम् आह अयम् एचः उपदेशे इति यदि एचः न उपदेशे तर्हि अथोपदेशे नैचः तर्हि उपदेशावस्थायाम् एचः न स्यात् ते वयं विज्ञास्यामः एज् विषये तत्र एच नाम एज् विषये तत्र कार्यं भवति। अग्रे तावत् उच्यते तत्तर्हि उपदेशग्रहणं करणीयम्। एतस्मिन् सूत्रे उपदेशस्य ग्रहणं करणीयं वा इति प्रश्नः भवति। उच्यते न कर्तव्यं प्रकृतम् अनुवर्तते। तात्पर्यं यथा एतत् सूत्रं वर्तते मीनाति मिनोति दीङां ल्यपि च अत्र उपदेशग्रहणं करणीयं स्यात्। उच्यते उपदेशग्रहणं सूत्रेण करणीयम् अपि तु पूर्वसूत्रात् अनुवर्तनीयं। न कर्तव्यं प्रकृतम् अनुवर्तते क्व प्रकृतम् आजेदुषे उपदेशे शिति इति। न चान्यार्थे प्रकृतम् अन्यार्थे भवति न च अन्यार्थे प्रकृतम् अर्थात् अन्यार्थे प्रकृत रूपेण पठितं यद् वर्तते तत् विषय विशेषेण एतस्य आवश्यकता सत्वात् अत्र दोषः न भवति। अर्थात् उपदेशग्रहणम् अत्र न करणीयम् अर्थितु आदेश उपदेश इति सूत्रात् अत्र उपदेशग्रहणस्य अनुवृत्तिर्भवति। तत्र उपदेशपदं प्रकृतेः विशेषणं विषय विशेषणेन त इह अर्थः अर्थात् विशेष विशेषणेन सह अर्थः प्रकटीकृतः भवति। न च अन्यार्थं प्रकृतम् अन्यार्थं भवति। अन्यार्थे प्रकृतं प्रयुक्तं सह अन्यार्थे प्रकृतं भवति। तो एवं अत्र भाष्यकारः कथयति यत्तावत् उच्यते न च अन्यार्थं प्रकृतम् अन्यार्थं भवति अन्यार्थमपि प्रकृतम् अन्यार्थं भवति। कथं यथा शान्त्यर्थं कुल्याः प्रणीयन्ते एवं तेन किं जायते यदा न चान्यार्थं प्रकृतम् अन्यार्थं भवति अन्यार्थं प्रकृतम् अन्यार्थं न भवति तदाम् अन्यार्थमपि प्रकृत्यर्थम् अन्यायार्थं भवति। अन्यार्थं यत् प्रकृतं तत् प्रकृतमपि अन्यार्थाय तत्र अन्यार्थे भवति। तद् यथा एवं एतस्य विषये चिन्तनमस्ति। अग्रे तावत् उच्यते यत्तावदुच्यते न च अन्यार्थं प्रकृतम् अन्यार्थं भवति अर्थात अन्य अर्थ विधानाय प्रयुक्तः यः शब्दः तर्हि क्रिया तत्र अत्र किं भवति जय श्री राम। एवं अग्रे उच्यते तत्र अन्यार्थमपि प्रकृतम् अन्यार्थं भवति शाल्यर्थं कुल्याः प्रणीयन्ते ताभ्यश्च पानीयं पीयते उपस्पृश्यते यः शालयश्च भाप्यन्ते। अर्थात अन्यार्थं यत् प्रकृतं वर्तते तद् अन्यार्थम् अपि भवति। यथा कुल्याः सन्ति किमर्थं सन्ति शाल्यर्थं शालयः पक्वाः स्युः इति कृत्वा कुल्याः प्रणीयन्ते किन्तु ताभ्यश्च कुल्याभ्यः पानीयं पीयते उपस्पृश्यते च शालयः शालयश्च भाव्यन्ते एतपि जायते। अग्रे तावत् उच्यते यदप्युच्यते न खल्वप्यन्यत् प्रकृतम् अनुवर्तमानात् अन्यत् भवति। न खल्वपि अन्यत् प्रकृतम् अनुवर्तनात्
प्रकृतम अनुवर्तनात् अन्यत् न भवति इत्यर्थः। कथं न भवति? यदा अत्र लोके लौकिकम् उदाहरणम् एकं दत्तमत्र भगवता भाष्यकारेण, यथा गोधा सर्पन्ति तत्र गोधैव भवति, सर्पः न भवति। नहीं गोधा शपन्ति सर्पणात् अहिर्भवति। तो अत्र उच्यते यत् अन्यार्थमपि प्रकृतम् अन्यार्थं भवति, यथा शाल्यर्थं कुल्या प्रणीयन्ते ताभ्यश्च पानीयं पीयते उत्स्पृश्यते च शालयश्च भाव्यन्ते, शालय अपि भाव्यन्ते तैः। यद्यप्युच्यते न खल्वन्यत् प्रकृतम् अनुसरामः, तो एवं किं समाधानम् एतस्य अपेक्षितं भवति इति जिज्ञासायाम् अत्र भाष्यकारः पुनः कथयति, यदप्युच्यते न खल्वपि अन्यत् प्रकृतम् अनुवर्तनात् अन्यत् भवति, नहीं गोधा सर्पन्ति सर्पणात् अहिर्भवति इत्युच्यते, किन्तु एतत् स्वरूपं नास्ति। तत्र अस्माभिः वक्तव्यमपि वर्तते। तो एवं यः अत्र ग्रंथकारः उदाहरति, न हि गोधा सर्पन्ति सर्पणात् अहिर्भवति। सर्पति इति सर्पः, यः कश्चिन् सर्पति सोऽपि सर्पः भवेत्। यदा गोधा यदा सर्पन्ति भवति तदा सर्पणात् अहिर्भवति। भवेत् द्रव्येषु एतदेवं स्यात्, द्रव्येषु एवं भवितुमर्हति। शब्दस्तु खलु येन येन अभिसंबते तस्य तस्य विषयको हो जाए। तो एवं द्रव्येषु एतदेवं भवति तद्विषये। शब्दस्तु खलु येन वेग येन येन अभिसंबध्यते तस्य तस्य विशेषकः भवति। शब्दः एवं भूतः वर्तते येन येन अभिसंबध्यते, येन येन येनशः यस् तत्र यस्य सम्बन्धः भवति। तो एवं उच्यते भवेदिदानीं। तो एवं अत्रोच्यते द्रव्येषु एतदेवं भवति। शब्दस्तु खलु येन येन अभिसंबध्यते तस्य तस्य विशेषकः भवति। येन येन संबध्यते इत्युक्ते येन येन सह तस्य संबंधः तादृशः भवति, क्रियाकारक भावरूपः। तस्य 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 विशेषकः भवति। तद् यथा गौः शुक्लः अश्वस्य शुक्लः। एवं अग्रे तस्य विषय भवति। शब्दस्तु खलु येन येन संबध्यते तस्य तस्य विशेषकः भवति। येन संबध्यते विशेषण रूपेण तस्य तस्य विशेषकः भवति। यथा गौः शुक्लः अश्वश्च। अत्र शुक्ल इत्यनेन सर्वस्य ज्ञानं भवति। तदेव अत्र उक्तं यत् शब्दस्तु खलु खलु येन संबध्यते यस्तु तस्य। तो एवं अग्रे तावत् वार्तिकं भवति। निमि निमि मिली मिलियाम खलचो हो प्रतिषेध। निमि मिलियाम खलचो प्रतिषेध। यदा अत्र वर्तते ईश नियमं नियमो एवं निमीलितायां खलचो प्रतिषेधः। निमीलिता विषये खल प्रत्ययस्य अच् प्रत्ययस्य प्रतिषेधः भवति। यथा ईशन नियमम् अत्र खल प्रत्ययः भवति। अत्र खल प्रत्ययान्तम् अत्र भवति ईशन नियमम् इति। अतएव अत्र तादृशम् उदाहरणम् अत्र दत्तं वर्तते। सुनिर्बलं
निमयो वर्तते विमयः तथा अत्र तत्र परिभाषा विषये यत् उक्तं वर्तते तद्विषये अत्र उच्यते निमीलितायां खलचो प्रतिषेधः वक्तव्यः। निमीलिता विषये निमीलीयां खल प्रत्ययस्य अच प्रत्ययस्य प्रतिषेधः भवति, खल प्रत्ययस्य बीजः भवति ईशान्यमं नियमयं सुनिमयं जय श्री राम। निमयः वर्तते इति नियमः, नियमयः इति एवं मी प्रत्ययस्य एवं मीङ् प्रत्ययस्य विषये ईषत् प्रमयम् अत्र मी इति संज्ञां परित्यज्य यादृशं स्वरूपं तस्य भवति। एवं अग्रे तावत् उच्यते मी धातो ईषत् प्रमयं सुप्रमयं प्रमयः वर्तते प्रमयः मी। तत्र एवं अग्रे तावत् उच्यते मी तत्र मी धातो ईषत् प्रमयम् ईषत् सुप्रमयं प्रमयो वर्तते ईशनियमयं सुनिमयं सुनिमयः एते प्रयोगाः अत्र ये वर्तन्ते ते मीय धातोः वर्तन्ते। एवं मी तत्र मी धातोः मिङ् धातुः भवति तस्य ईषत् प्रमयम् ईषत् सुप्रमयम् ईषद् विलयं सुविलयं विलयो वर्तते विलयः। अत्रापि प्रत्ययः भवति। तो अनेन किम् आयातं विवेचने अनेन उच्यते अचाद्य च ह्रस्वश्च सामान्यग्रहणं भवति। तो एवं अत्र एतस्य सूत्रस्य व्याख्यानं सम्पद्यते। अग्रे सूत्रं वर्तते विभाषा लीयते। विभाषा लीयते इति सूत्रविषये काशिकाकारः वदति यत् ल्यपि इति वर्तते। मीनाति मीनोति नीङां ल्यपि च इत्यस्मात् अत्र ल्यपि इति अनुवर्तते। आदेच उपदेशे इत्यपि अनुवर्तते। तेन लीय संश्लेषणे इति दिवादिगणस्य धातुः लीस् श्लेषणे क्राय धातोः विवर्तते। अग्रे तावत् उच्यते यत् लिंग श्लेषणे दिवादिगणे पठितः लिश्लेषणे इति क्रादौ पठितः तयोः उभयोरपि यकार निर्देशः स्मर्यते। यकारस्य निर्देशः लीयते धातोः ल्यपि च एचस्य उपदेशे एव अलोन्त्यस्य स्थाने विभाषा आदेशः प्राप्नोति। अग्रे तावत् उच्यते यदा इत्थमुक्तं लिङ्गश्लेषणे इति दिवादिः श्लोषणे इति क्रादिः तयोः उभयोरपि यकारानुदस्य निर्देशः वर्तते। एवमेव अग्रे तत्र उच्यते लीश्लेषणे इति क्रादिः धातुः वर्तते। तयोः उभयोरपि यकार निर्देशः वर्तते। लीयते धातोः ल्यपि च अग्रे तावत् उच्यते यत् तयोः उभयोरपि यकार निर्देशः स्मर्यते। लीयते धातोः ल्यपि च एचश्च विषये उपदेशे एव अलोन्त्यस्य स्थाने विकल्पेन अत्राकारादेशः भवति। तेन विपूर्वक लुङि धातोः संन्यासे अर्थे यदा वर्तते तत्रापि लुग् जायते। एवमेव
अत्र लीयते धातोः ल्यपि च एचस्य विषये उपदेश एव अलोन्त्यस्य स्थाने विभाषा आकारादेशः भवति। प्रयोगाः भवन्ति ल्यपि इत्यस्य विलाता। एवमेव अत्र जायते। अग्रे तावत् उच्यते यत् लीयते धातोः ल्यपि च एचस्य विषये उपदेशे एव अलोन्त्यस्य स्थाने विभाषा अर्थात विकल्पेन आकारादेशः भवति। विकास विलास एवं अत्रैव उच्यते लीयते धातोः ल्यपि च एचस्य विषये उपदेशे एव अलोन्त्यस्य स्थाने विभाषा आकारादेशः भवति अर्थात विकल्पेन भवति। यथा विलाता विलातुं विलाय विलातव्यम् एतानि रूपाणि भवन्ति। एवं एक तुन प्रत्यय विलेता विलेतुं विलेतव्यम् इति अत्र निर्लोभः भवति। नि मी मिलियां खलचोः प्रतिषेधो वक्तव्यः। नि पूर्वक मी धातु स्वतंत्र मी धातु और तत्रैव अत्र धातोः पाठः अत्र यः वर्तते तद्विषये किञ्चित् वक्तव्यम्। नि मी मिल एतेषां धातूनां खलचोः प्रतिषेधः भवति। खलचोः प्रतिषेधः ईषत् प्रमयः वर्तन्ते। ईषत् तो एवं ईषत् प्रमयो वर्तते इति निमि इत्यस्य उदाहरणं वर्तते। ईषन् नियमः ईषद् वर्तते। एतद् विषये उच्यते यत् ईषत् प्रमयो वर्तते ईषत् नियमः अत्र नोचितः। कथमिति ईषन् नियमो वर्तते ईषद् विलयो वर्तते। अत्र तु लियः व्यवस्थित विभाषा विज्ञानात् सिद्धं तस्य कृते पुनः सौन्दर्यवर्धनं यादृशं स्वरूपं वर्तते तन्नोच्यते। तो ईषन् निमयो वर्तते। ईषद् विलयो वर्तते। अत्र किं जायते अत्र लियः व्यवस्थित विभाषा विज्ञानात् अत्र वैकल्पिकम् आत्मं भवति। एवं च प्रलम्भन शालनीकरणयोश्चरणौ नित्यम् आत्मं भवति। एवमेव तत्र प्रलम्भन शालिनीकरणयोश्चरणौ नित्यम् आत्मं भवति। प्रलम्भन विषये शालिनीकरण विषये णौ परे नित्यम् आत्मं भवति। कस्त्वम् उल्लापयते। एवं एतद् विषये विवेचनं जातम्। अग्रे तावत् भाष्यदृष्ट्या अत्र विचारः क्रियते। भाष्यकारः किं कथयति विभाषा लीयते इति सूत्र विषये केवलम् एतदेव भाष्यकारः कथयति यत् किमिदं लीयते इति। लीयते इत्यस्य का आवश्यकता उच्यते लिनाति लीयत्योर् यका निर्देशः। अत्र यका अर्थात यक प्रत्ययस्यापि तत्र चर्चा वर्तते। तेन शना निर्देशे लीनातेर् ग्रहणं न स्यात्। शना निर्देशे लीनाति ग्रहणं न स्यात्। एवं एतस्य अत्र व्याख्यानं जातं विभाषा लीयते इति सूत्रस्यापि अग्रे सूत्रं वर्तते विभेतेर्हेतुभये। विभेतेर्हेतुभये इति सूत्रविषये अत्र काशिकाकारः कथयति यत् तत्र अत्र
भेतिर्हेतुभेति सूत्रे चिरिस्फोरोर्णौ णौ इति सूत्रेण तरणौ इत्यस्य अनुवृत्तिर्भवति। विभाषा इत्यस्य अनुवृत्तिः अत्र विभाषा लीयते इत्यस्मात् सूत्रात् भवति। फलतः एतस्य अर्थः काशिकाकारः वदति विगति प्रजनकान्त्य सनखादनेषु अत्र इत्यस्य धातोः प्रजने वर्तमानस्य णौ परतः विभाषा अकारादेशो भवति एवं उक्तव्यं वर्तते। तेन पुरो वातो गाः प्रवायति एवं अत्रोच्यते यत अत्र विभाषा इत्यस्यापि अनुवृत्तिर्भवति णौ इत्यस्यापि अनुवृत्तिर्भवति। हेतु इह पारिभाषिकः स्वतन्त्रस्य प्रयोजकः सति ततो यत् भयम् हेतु ही परिभाषिकः कः कथं भूतः प्रयोजक रूपः प्रयोजक रूपात्र हेतु गृह्यते। ततो यत् भयम् तो स यस्य भयस्य साक्षात् हेतु सः हेतुः यस्य भय साक्षात् हेतु भवति तद् भयम् हेतु भयम् उच्यते। तत्र वर्तमानस्य इभि भय इत्यस्य धातोः णौ परतः विकल्पेन आकारादेशः भवति। यथा मुंडो भापयते मुंडो भीषयते जटिलो भापयते जटिलो भीषयते एवं भीष्मेर हेतु भये इत्यात्मनेपदं भिये हेतु भये इति शुक अत्र आत्मपक्षे न भवति। तेन लिभियो रीकारस्य प्रश्लेष निर्देशात् ईकारान्तक्रिया सुविधीयते। तत्र अत्र ही कुंचिकातो भयं कारणात् न हेतुर्देवदत्तात् इति हेतु भये किम इत्यस्य विषये अत्र काशिकाकारेण एतस्य व्याख्यानं कृतं। भाष्ये तावत् हेतु भय इति किमर्थम् इति विषये कुंचिकाया एनं भापयति अहिना एनं भाययति इत्यत्रापि आत्मं न भवेत् इति कृत्वा अत्र हेतु भय इत्युक्तं वर्तते। हेतु भय इत्युच्यमानेऽपि अत्र प्राप्नोति एतदपि हेतु भयं यदा इत्थं कश्चन शंकितवान् तदा कथयति भाष्यकार समाधानाय हेतु भय इति नैवं विज्ञाते हेतुर्भयं हेतु भयं हेतु भयः इति। कथं तर्हि हेतुरेव भयम् इति हेतु भयं हेतुः एव भयं यत्र भवति तादृशः हेतु भयः कथ्यते। यदि सः हेतु भयं भवति तदा तत्र प्रवृत्तिः भवति एवं रूपेण तस्य व्याख्यानं कृतवान्। अग्रे तावत् सूत्रं भवति सृजदृशोर्झल्यमकिति। सृजदृशोर्झल्यमकिति इति सूत्रविषये पूर्वं काशिका दृष्ट्या वयं विचारयामः। काशिकाकारः कथयति सृज विसर्गे दृशिर प्रेक्षणे इत्येतयोः धातोः झलादौ अकिति प्रत्यये परे अमागमः भवति। यथात्र सृज धातुः तस्मात् त्रिच प्रत्ययः तदा सृज त्रिच इत्यत्र सृज दिशोर्झल्यमकिति सूत्रेण अत्र अमागमे यणि च सति स्रस् इति भवति स्रज इति भवति त्रिच प्रत्ययः। अत्र सृज जकारस्य अत्र षकारे ष्टोत्वादिकारे कृते सति स्रष्टा स्रष्टुं तत्र त्रिचि स्रष्टा इति तुमुन स्रष्टुम इति अथ च तब्यत् प्रत्यये स्रष्टव्यम् इति भवति। एवं दृश धातु इत्यत्रापि अमिषति त्रिचि द्रष्टा इति तुमुनि द्रष्टुम इति एवं तब्यत् इत्यत्र द्रष्टव्यम् इति रूपं भवति। अत्र लघूपध गुणापवादः अयम् अमागमः। अत्रैव सृज धातोः
लुङ् लकारस्यापि रूपम् अत्र दत्तं वर्तते अस्राक्षीत् इति, अद्राक्षीत् इति। सिच् वृद्धि रविकृते भवति, पूर्वं तु बाध्यते। अत्र झलि इति किमर्थं कृतं? तो अझलि परे न भवति। यथा सृज धातोः अत्र ल्युट् प्रत्यये सर्जनं दर्शनम् इत्येव भवति, सृजनं न भवति, दर्शनं न भवति, अर्थात् अम् प्रत्ययः न जायते, अम् आगमः न भवति। अकिति इति उक्तं वर्तते। तेन सृष्टः दृष्टः, तत्र सृज धातोः दृश धातोः यदा क्त प्रत्ययः अत्र कित् प्रत्ययः वर्तते अत्रापि अम् आगमः न भवति। धातोः स्वरूप ग्रहणे तत्प्रत्यय कार्य विज्ञानात् इह न भवति। रज्जु सृड्भ्यां देव दृग्भ्याम अत्र न भवति। कथम? अत्र धातोः स्वरूपतः ग्रहणम् उच्यते, न तु धातु घटितस्य कस्यचित् शब्दस्य तत्र ग्रहणं भवति इत्युक्तं वर्तते। अत्रैव भाष्यदृष्ट्या अपि विचारः क्रियते। भाष्यकारः कथयति अमि संग्रहणम्, अमि संग्रहणं कर्तव्यम्। तो अमि संग्रहणं करणीयम् इति भाव कथयति अत्र भाष्यकारः वार्तिककारः च। किमिदं संग इति? संग इति किमर्थम्? भाष्यकारः कथयति संग इति कश्चन प्रत्ययः नास्ति, न च आदेशः वर्तते। तर्हि कथं भूतं वर्तते? संग इति प्रत्याहार ग्रहणम्। अत्र प्रत्याहारः भवति। प्रश्नः भवति कस्मात् आरभ्य कस्मात् पर्यन्तम् अत्र तत्र प्रत्याहारः जायते। कोऽस्य निविष्टानां प्रत्याहारः उच्यते सनः प्रभृति आम हिङो ङकारात्। अर्थात अत्र सन प्रत्ययात् प्रत्यय घटकात् सकारात् आरभ्य हिंग प्रत्यय ङकार पर्यन्तम् अत्र भवति इति तात्पर्यं वर्तते। प्रश्नः भवति किं प्रयोजनं? तदा उच्यते क्युप् प्रतिषेधार्थं प्रथम प्रयोजनम् उक्तं वर्तते। किंवन्तस्य मा भूत्, किंवन्तस्य न स्यात्। यथा अत्र रज्जुं सृजति इति रज्जु षट्, अत्र क्युप् प्रत्ययान्तः षट् शब्दः वर्तते। एवं देवं पश्यति इति देवदृक् अत्रापि न भवति। उच्यते एतत् कथनस्य आवश्यकता नास्ति, एतत् उक्तमेव। किमुक्तं? धातोः स्वरूप ग्रहणे तत्प्रत्यय विज्ञानात् सिद्धम्। धातोः स्वरूप ग्रहणं यद् भवति तत्रैव अत्र तु स्वरूप ग्रहणं तथा नास्ति इति कृत्वा अत्र दोषः। तो एवं रूपेण एतेषां सूत्राणां भाष्यकारः सम्यक्तया व्याख्यानं विदधाति। तस्य तेषां तत्त्वसूत्राणां यादृशं तत्र रहस्यं वर्तते सर्वं तत्र प्रकाशयति भाष्यकारः। अत्रैव विरम्यते। सर्वेभ्यो नमः। जयतु संस्कृतं, जयतु भारत।